सदाशिवशाकिनी कवचम्। श्री आनन्दभैरव उवाच। कथितं शाकिनी सारं सदाशिवफलोदयं श्रुतं परमकल्याणं भेदभाषाक्रमोदयम्। इदानीं श्रोतुमिच्छामि कवचं सारदुर्लभं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। वदकान्ते शब्दमयि यदि स्नेहोऽस्ति मां प्रति। आनन्दभैरवं नत्वा सोवाचानन्दभैरवी। श्री आनन्दभैरवी उवाच। गुरोः परमकल्याणं कवचं कथये तव सदाशिवस्य शाकिन्या भैरवानन्दविग्रह। शृणुष्व कामदं नामाद्भुतं कवचमङ्गलं त्रैलोक्यसारभूतं च सर्वविज्ञानविवर्धनं सर्वमन्त्रौघनिकरं ज्ञानमात्रेण सिद्ध्यति सर्वगूढप्रियानन्दं सामरस्यं कुलान्तरं प्रचण्डचण्डिकातुल्यं सर्वनिर्णयसाक्षिणं सर्वबुद्धिकरानन्दं कुलयोगिमनोगतं रामसेव्यं शिवं शम्भुसेवितं विशनाशनम् अप्रकाश्यं महायोगं धनारोग्यविवर्धनं सर्वसौभाग्यजननं सर्वानन्दकरं परं सर्वतन्त्रदुर्लभं यत्कथितं रुद्रयामले। विनियोगकथनम् अस्य श्रीशाकिनी सदाशिवकामना नाम महाकवचस्य सदाशिवऋषिर्गायत्री छन्दः शाकिनी देवता सकलहरीं जीवबीजं मायास्त्रशक्तिः कामस्वाहा कीलकं वज्रं दंष्ट्राघोरघर्घरा महोग्रा शाकिनी शक्तिः सदाशिवमहामन्त्रसिद्धये विनियोगः। ॐ प्रभावा सदा पातु महाकाशाधिशाकिनी त्रिगुणा चण्डिका पातु क्रोधदंष्ट्राकरालिनी अनन्तानन्तमहिमा महास्त्रदलपङ्कजं पूर्वाण्डं पातु सततं गायत्री सविता मम। आकाशवाहिनी देवी शिरोमङ्गलमद्भुतं सर्वदा पातु मे गुह्यं लिङ्गं चक्रं सुधामयं महामण्डलमध्यस्था पातु मे भालमण्डलं सहस्रशतकोटीन्दुयोगिनी गणमण्डलं महाचक्रेश्वरी पातु महाचक्रेश्वरो मम। मुखाब्जं चण्डिका देवी दन्तावलिमनन्तकः जिह्वाग्रं तालुमूलस्था तालुमूलं मनोजवः तीक्ष्णदंष्ट्रादन्तमध्यं कण्ठाग्रं चिबुकं शिवः सदा पातु षोडशारं शाकिनी श्रीसदाशिवः। कण्ठमध्यस्थितं पातु महामोहविनाशिनी प्रेतराजः सदा पातु महादेवी स्वपङ्कजं विद्यादेवी महाशक्तिः कूटस्थानं सदाशिवः। महाकाशावलघ्नी मे धूम्रां भोजं च धूर्जटी कौमुदी पटलाङ्गी मे वर्णषोडशसंज्ञकम् अकारादिकान्तवर्णान् श्रीदेवी परिपातु मे। हेमचित्ररथस्था मे चित्रिणी पातु मे मधु अपर्णाया विशुद्धं मे षोडशी षोडशाक्षकं पञ्चदुर्गा सहदेवः प्रत्येकं पातु मे दलं दीपमासहल्कीं मे प्रवरा पातु मे बला व्यापनी च नवच्छिन्ना पातु मे दलमण्डलम् अकालतारिणी दुर्गा शुक्रं चक्रं सदावतु शाकिनी सो महामाया परिवारान्वितावतु पञ्चरश्मि नीलकण्ठो मधुपूरं स्वपीठकं सदा पातु कण्ठपङ्के रुहाश्रयस्वरानपि कण्ठस्वर्गः सदा पातु कन्दर्पेशो मनोगतिः शाकिनी शाकविभवा शाकेशी शाकशम्भवा शाकम्भरीश्वरा पातु सुमनादलषोडशं सदाशिवः सदा पातु परिवारगणैः सह हृदयं शाकिनी देवी शिरःस्थानं सदावतु काकिनी सहितं पातु द्वादशारं कुलेश्वरी दलद्वादशकं पातु कामनाथः सदाशिवः अभेदरूपिणी पातु कादिकान्ताक्षरं मम। वाणी मे हृदयग्रन्थिर्देशं तु कपिलेश्वरः। पायान्मेघं च सूर्यास्य विमाया हृत्सु कर्णिकां। तालहस्ता महावाणी पातु मे हृदयान्तरं। शोषिणी मोहिनी वह्निः पातु मे हृदयाम्बुजं। पिलापिप्पलादेशो रतिर्मे हृदयेप्सितं। योगिनी कुलदन्तश्च पातु मे हृत्स्वरानपि। केकरेशो गूढसंज्ञा वज्रधारी हृदम्बुजं। एकलिङ्गी सदा पातु हृदयान्तः शिवं मम। तदधो मण्डलं पातु भेदाभेदविवर्जिता। अकाललक्षणः पातु पाशनी नाभिमण्डलं। कालकूटस्वरूपो मे नाभिपद्मं प्रपातु मे। चन्द्रचूडा विधुमुखी शाकिनी मे दशाम्बुजं। त्रिवृत्ताकारमुद्रा मे पातु रुद्रश्चलाकिनीं। त्रिखण्डारोहणः पातु डादिभान्ताक्षरानपि। कालिका कपिला कृष्णा घना बाला कपालिनी। ललिता तारिणी सर्वां महामाया दशक्षदं। परिपातु कामदुर्गा लाकिनी पातु मे सदा। सदाशिवः पातु नित्यं मणिपूरं कुलस्थलं। जाड्यनाशकरी दुर्गा मुण्डमाला विभूषिता। मां पातु सप्तरोधात्मा केशवेशी महापदम्। अभया चण्डिका कृष्णा कालिका कुलपण्डिता। वज्रवर्णाधराणाख्या धराधात्री क्षमा रमा। वासुकी वसुधा वाच्या सर्वाणी सर्वमङ्गला। पार्वती सर्वशक्तिस्था पार्वणे परिपातु मां। रणे राजकुले द्यूते वादे मानापमानके। गेहे रण्डे प्रान्तरे च जले च नलमध्यके। सर्वाणि सर्वदा पातु महातन्त्रार्थभूषिता। विजया पद्मनी जाया जानकी कमलावती। एताः पान्तु दिग्विदिक्षु महापातकनाशनाः। अन्तरं पातु लिङ्गस्था लिङ्गमूलाम्बुजं मम। कर्णिकां पातु सततं काञ्चीपीठस्थिता शिवा। अतिवेगान्विता पातु वह्निमण्डलमेव मे। राक्षसी सा सदा पातु जम्बुद्वीपनिवासिनी। जाह्नवी भास्करा मौना मलयस्था मलाङ्गजा। मतितप्ता पापहन्त्री परिपातु विभाकरी। लयस्थानं सदा पातु कुञ्जरेश्वरसंस्थिता। विंशन्त्यर्णमहाविद्या लम्बमाना कुलस्थली। मन्दिरे पातु मां नित्यं वित्तसंहारकारिणी। अनन्तशयना पातु वटमूलनिवासिनी। प्रलये मां काली पातु वटपत्रनिवासिनी। केवलाख्या सदा पातु महाकूर्चस्वरूपिणी। आयुरारोग्यदात्री मे धनं राज्यं सदावतु। कामरूपं गृहं पीठं परिपातु महाबला। बलाका घोरदंष्ट्रा मे उदरं पातु सर्वदा। सर्वरोगहरा पातु मुण्डमाला विभूषिता। आनन्दो नन्दनाथो मे हृदूर्ध्वाब्जं सदावतु। षट्पद्मं सर्वदा पातु नानारूपविहारिणी। अकलङ्का निराधारा नित्यपुष्टा निरीन्द्रिया। षोडशोर्ध्वं महापद्मं द्विदलं पातु सर्वदा। दिग्विदिक्षु सदा पातु साकिन्याद्यष्टशक्तयः। अतिगुप्तस्थलं पातु पापनाशकरी परा। छालनाख्या लिङ्गगुह्ये पातु मे पावनं प्रभा। विप्रचित्ता कोटराक्षी लिपिभूता सरस्वती। चतुर्दलं सदा पातु विभूतिः कामया सह। पान्तु विद्याः सदैताश्च रिपुपक्षविनाशनाः। कटिदेशं सदा पातु चामुण्डा शूलधारिणी। त्रिनेत्रा सर्वदा पातु भूर्भुवः स्वः स्वरूपिणी। वसन्तादिकलाः पान्तु पामरोग्रप्रतापिनी। षड्भुजा सर्वदा पातु वेदहस्ता प्रपातु माम्। अतिविद्या सर्वविद्या चण्डविद्या प्रपातु माम्। वारुणी मदिरा पातु सर्वाङ्गं शाकिनी मम। गृहोदरी सदा पातु सर्वाङ्गं वज्रधारिणी। उल्कामुखी सदा पातु भृगुवंशसमुद्भवा। अकालतारिणी दुर्गा ललिता धर्मधारिणी। विंशतिर्णा महाविद्या सर्वत्र सर्वदावतु। हसकलहरीं विद्या परिपातु सदाशिवा। सहस्रवदना वाणी परिपातु जलोदरी। जलरूपा सदा पातु महोज्ज्वलकलेवरा। षोडशी शकलहरीं सर्वाणी पातु पार्वती। महामत्ता सदा पातु कामनाथप्रपूरका। वामदेवी सदा पातु सर्वांगे देहदेवता। कामपीठस्थिता दुर्गा परिवारगणावृता। सदाशिवः सदा पातु सामवेदस्वरूपगा। श्मशानवासिनी देवी महाकालसमन्विता। आर्या देवी सदा पातु माता पातु महाकला। सर्वत्र कपिला पातु महाभगवतीश्वरी। फलश्रुतिकथनम् इति ते कथितं नाथ महाविद्याफलप्रदं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अतिगुह्यतरं ज्ञानं कवचं सर्वसिद्धिदम्। अमलोदारचित्तः सन् पूजयित्वा सदाशिवं। तथा श्रीशाकिनी देव्याः पूजनं सुमहत्फलम्। राज्यदं धनदं वाञ्छा सिद्धिदं धर्मसिद्धिदं। वाचां सिद्धिं करे प्राप्य अष्टसिद्धिः करे भवेत्। काकिनी दर्शनं प्राप्य शाकिनी दर्शनं भवेत्। मन्त्रसिद्धिं तन्त्रसिद्धिं क्रियासिद्धिं लभेत् ध्रुवम्। आकाशगामिनी सिद्धि करे तस्य विराजते। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। धृत्वा कवचराजं तु राजत्वं लभते ध्रुवम्। महापातककोटिश्च हत्वा राजत्वमालभेत्। वने वृक्षतले स्वस्थमूले स्थित्वा पठेद्यदि। त्रिसन्ध्यं दशधा जप्त्वा शतधा वा सहस्रधा। स भवेत् कल्पवृक्षेशो भूमिशो नात्र संशयः। कोटिवर्षसहस्राणि चिरजीवी स योगिराट्। महासिद्धो भवेद्धीमान् महापातकनाशकृत्। मासार्धेन भवेद् योग्यो विप्रो गुणसमन्वितः। वर्षैकेण क्षत्रियश्च वैश्यो वर्षचतुष्टये। शूद्रो द्वादशवर्षेण योगी भवति पाठतः। एवं महाफलं नित्यं कवचं यः पठेत् सुधीः। भोगमोक्षौ करे तस्य किमन्यैर्बहुभाषितैः। आनन्दभैरव उवाच। कथितं शाकिनीसारं सदाशिवफलोदयं। श्रुतं परमकल्याणं भेदभाषाक्रमोदयम्। इदानीं श्रोतुमिच्छामि कवचं सारदुर्लभं। यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। वदकान्ते शब्दमयि यदि स्नेहोऽस्ति मां प्रति। आनन्दभैरवं नत्वा सोवाचानन्दभैरवी। श्री आनन्दभैरवी उवाच। गुरोः परमकल्याणं कवचं कथये तव। सदाशिवस्य शाकिन्या भैरवानन्दविग्रह। शृणुष्व कामदं नामाद्भुतं कवचमङ्गलं। त्रैलोक्यसारभूतं च सर्वविज्ञानविवर्धनं। सर्वमन्त्रौघनिकरं ज्ञानमात्रेण सिद्ध्यति। सर्वगूढप्रियानन्दं सामरस्यं कुलान्तरं। प्रचण्डचण्डिकातुल्यं सर्वनिर्णयसाक्षिणं। सर्वबुद्धिकरानन्दं कुलयोगिमनोगतं। रामसेव्यं शिवं शम्भुसेवितं विशनाशनं। अप्रकाश्यं महायोगं धनारोग्यविवर्धनं। सर्वसौभाग्यजननं सर्वानन्दकरं परं। सर्वतन्त्रदुर्लभं यत्कथितं रुद्रयामले। विनियोगकथनम्। अस्य श्रीशाकिनी सदाशिवकामना नाम महाकवचस्य सदाशिव ऋषिर्गायत्री छन्दः। शाकिनी देवता। सकलहरीं जीवबीजं। मायास्त्रशक्तिः। कामस्वाहा। कीलकं वज्रं। दंष्ट्राघोरघर्घरा महोग्रा शाकिनी शक्तिः। सदाशिवमहामन्त्र सिद्धये विनियोगः। ॐ प्रभावा सदा पातु महाकाशाधिशाकिनी। त्रिगुणा चण्डिका पातु क्रोधदंष्ट्राकरालिनी। अनन्तानन्तमहिमा महास्त्रदलपङ्कजं। पूर्वाण्डं पातु सततं गायत्री सविता मम। आकाशवाहिनी देवी शिरोमङ्गलमद्भुतं। सर्वदा पातु मे गुह्यं लिङ्गं चक्रं सुधामयं। महामण्डलमध्यस्था पातु मे भालमण्डलं। सहस्रशतकोटीन्दुयोगिनी गणमण्डलं। महाचक्रेश्वरी पातु महाचक्रेश्वरो मम। मुखाब्जं चण्डिका देवी दन्तावलिमनन्तकः। जिह्वाग्रं तालुमूलस्था तालुमूलं मनोजवः। तीक्ष्णदंष्ट्रादन्तमध्यं कण्ठाग्रं चिबुकं शिवः। सदा पातु षोडशारं शाकिनी श्रीसदाशिवः। कण्ठमध्यस्थितं पातु महामोहविनाशिनी। प्रेतराजः सदा पातु महादेवी स्वपङ्कजम्। विद्यादेवी महाशक्तिः कूटस्थानं सदा शिवः। महाकाशावलघ्नी मे धूम्रां भोजं च धूर्जटी। कौमुदी पटलाङ्गी मे वर्णषोडशसंज्ञकम्। अकारादिकान्तवर्णान् श्रीदेवी परिपातु मे। हेमचित्ररथस्था मे चित्रिणी पातु मे मधु। अपर्णाया विशुद्धं मे षोडशी षोडशाक्षकम्। पञ्चदुर्गा सहदेवः प्रत्येकं पातु मे दलम्। दीपमासहल्कीं मे प्रवरा पातु मे बला। व्यापनी च नवच्छिन्ना पातु मे दलमण्डलम्। अकालतारिणी दुर्गा शुक्रं चक्रं सदावतु। शाकिनी सो महामाया परिवारान्वितावतु। पञ्चरश्मि नीलकण्ठो मधुपूरं स्वपीठकं। सदा पातु कण्ठपङ्के रुहाश्रयस्वरानपि। कण्ठस्वर्गः सदा पातु कन्दर्पेशो मनोगतिः। शाकिनी शाकविभवा शाकेशी शाकशम्भवा। शाकम्भरीश्वरा पातु सुमनादलषोडशम्। सदा शिवः सदा पातु परिवारगणैः सह। हृदयं शाकिनी देवी शिरःस्थानं सदावतु। काकिनी सहितं पातु द्वादशारं कुलेश्वरी। दलद्वादशकं पातु कामनाथः सदा शिवः। अभेदरूपिणी पातु कादिकान्ताक्षरं मम। वाणी मे हृदयग्रन्थिर्देशं तु कपिलेश्वरः। पायान्मेघं च सूर्यास्या विमाया हृत्सुकर्णिकां। तालहस्ता महावाणी पातु मे हृदयान्तरं। शोषिणी मोहिनी वह्निः पातु मे हृदयाम्बुजं। पिलापिप्पलादेशो रतिर्मे हृदयेप्सितं। योगिनी कुलदन्तश्च पातु मे हृत्स्वरानपि। केकरेशो गूढसंज्ञा वज्रधारी हृदम्बुजम्। एकलिङ्गी सदा पातु हृदयान्तः शिवं मम। तदधो मण्डलं पातु भेदाभेदविवर्जिता। अकाललक्षणः पातु पाशिनी नाभिमण्डलम्। कालकूटस्वरूपो मे नाभिपद्मं प्रपातु मे। चन्द्रचूडा विधुमुखी शाकिनी मे दशाम्बुजम्। त्रिवृत्ताकारमुद्रा मे पातु रुद्रश्चलाकिनीं। त्रिखण्डारोहणः पातु डादिभान्ताक्षरानपि। कालिका कपिला कृष्णा घना बाला कपालिनी। ललिता तारिणी सर्वां महामाया दशक्षदम्। परिपातु कामदुर्गा लाकिनी पातु मे सदा। सदाशिवः पातु नित्यं मणिपूरं कुलस्थलम्। जाड्यनाशकरी दुर्गा मुण्डमाला विभूषिता। मां पातु सप्तरोधात्मा केशवेशी महापदम्। अभया चण्डिका कृष्णा कालिका कुलपण्डिता। वज्रवर्णाधराणाख्या धराधात्री क्षमा रमा। वासुकी वसुधा वाच्या सर्वाणी सर्वमङ्गला। पार्वती सर्वशक्तिस्था पार्वणे परिपातु मां। रणे राजकुले द्यूते वादे मानापमानके। गेहे रण्डे प्रान्तरे च जले च नलमध्यके। सर्वाणि सर्वदा पातु महातन्त्रार्थभूषिता। विजया पद्मनी जाया जानकी कमलावती। एताः पान्तु दिग्विदिक्षु महापातकनाशनाः। अन्तरं पातु लिङ्गस्था लिङ्गमूलाम्बुजं मम। कर्णिकां पातु सततं काञ्चीपीठस्थिता शिवा। अतिवेगान्विता पातु वह्निमण्डलमेव मे। राक्षसी सा सदा पातु जम्बुद्वीपनिवासिनी। जाह्नवी भास्करा मौना मलयस्था मलाङ्गजा। मतितप्ता पापहन्त्री परिपातु विभाकरी। लयस्थानं सदा पातु कुञ्जरेश्वरसंस्थिता। विंशन्त्यर्णमहाविद्या लम्बमाना कुलस्थली। मन्दिरे पातु मां नित्यं वित्तसंहारकारिणी। अनन्तशयना पातु वटमूलनिवासिनी। प्रलये मां काली पातु वटपत्रनिवासिनी। केवलाख्या सदा पातु महाकूर्चस्वरूपिणी। आयुरारोग्यदात्री मे धनं राज्यं सदावतु। कामरूपं गृहं पीठं परिपातु महाबला। बलाका घोरदंष्ट्रा मे उदरं पातु सर्वदा। सर्वरोगहरा पातु मुण्डमाला विभूषिता। आनन्दो नन्दनाथो मे हृदूर्ध्वाब्जं सदावतु। षट्पद्मं सर्वदा पातु नानारूपविहारिणी। अकलङ्का निराधारा नित्यपुष्टा निरीन्द्रिया। षोडशोर्ध्वं महापद्मं द्विदलं पातु सर्वदा। दिग्विदिक्षु सदा पातु साकिन्याद्यष्टशक्तयः। अतिगुप्तस्थलं पातु पापनाशकरी परा। छालनाख्या लिङ्गगुह्ये पातु मे पावनं प्रभा। विप्रचित्ता कोटराक्षी लिपिभूता सरस्वती। चतुर्दलं सदा पातु विभूतिः कामया सह। पान्तु विद्याः सदैताश्च रिपुपक्षविनाशनाः। कटिदेशं सदा पातु चामुण्डा शूलधारिणी। त्रिनेत्रा सर्वदा पातु भूर्भुवः स्वः स्वरूपिणी। वसन्तादिकलाः पान्तु पामरोग्रप्रतापिनी। षड्भुजा सर्वदा पातु वेदहस्ता प्रपातु माम्। अतिविद्या सर्वविद्या चण्डविद्या प्रपातु माम्। वारुणी मदिरा पातु सर्वाङ्गं शाकिनी मम। गृहोदरी सदा पातु सर्वाङ्गं वज्रधारिणी। उल्कामुखी सदा पातु भृगुवंशसमुद्भवा। अकालतारिणी दुर्गा ललिता धर्मधारिणी। विंशतिर्णा महाविद्या सर्वत्र सर्वदावतु। हसकलहरीं विद्या परिपातु सदा शिवा। सहस्रवदना वाणी परिपातु जलोदरी। जलरूपा सदा पातु महोज्ज्वलकलेवरा। षोडशी शकलहरीं सर्वाणी पातु पार्वती। महामत्ता सदा पातु कामनाथप्रपूरका। वामदेवी सदा पातु सर्वाङ्गे देहदेवता। कामपीठस्थिता दुर्गा परिवारगणावृता। सदाशिवः सदा पातु सामवेदस्वरूपगा। श्मशानवासिनी देवी महाकालसमन्विता। आर्या देवी सदा पातु माता पातु महाकला। सर्वत्र कपिला पातु महाभगवतीश्वरी। फलश्रुतिकथनम् इति ते कथितं नाथ महाविद्याफलप्रदं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अतिगुह्यतरं ज्ञानं कवचं सर्वसिद्धिदम्। अमलोदारचित्तः सन् पूजयित्वा सदाशिवं। तथा श्रीशाकिनी देव्याः पूजनं सुमहत्फलम्। राज्यदं धनदं वाञ्छासिद्धिदं धर्मसिद्धिदं। वाचां सिद्धिं करे प्राप्य अष्टसिद्धिः करे भवेत्। काकिनी दर्शनं प्राप्य शाकिनी दर्शनं भवेत्। मन्त्रसिद्धिं तन्त्रसिद्धिं क्रियासिद्धिं लभेत् ध्रुवम्। आकाशगामिनी सिद्धि करे तस्य विराजते। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। धृत्वा कवचराजं तु राजत्वं लभते ध्रुवम्। महापातककोटिश्च हत्वा राजत्वमालभेत्। वने वृक्षतले स्वस्थमूले स्थित्वा पठेद्यदि। त्रिसन्ध्यं दशधा जप्त्वा शतधा वा सहस्रधा। स भवेत् कल्पवृक्षेशो भूमिशो नात्र संशयः। कोटिवर्षसहस्राणि चिरजीवी स योगिराट्। महासिद्धो भवेद्धीमान् महापातकनाशकृत्। मासार्धेन भवेद् योग्यो विप्रो गुणसमन्वितः। वर्षैकेण क्षत्रियश्च वैश्यो वर्षचतुष्टये। शूद्रो द्वादशवर्षेण योगी भवति पाठतः। एवं महाफलं नित्यं कवचं यः पठेत् सुधीः। भोगमोक्षौ करे तस्य किमन्यैर्बहुभाषितैः। आनन्दभैरव उवाच। कथितं शाकिनीसारं सदाशिवफलोदयं श्रुतं परमकल्याणं भेदभाषाक्रमोदयम्। इदानीं श्रोतुमिच्छामि कवचं सारदुर्लभं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। वदकान्ते शब्दमयि यदि स्नेहोऽस्ति मां प्रति। आनन्दभैरवं नत्वा सोवाचानन्दभैरवी। श्री आनन्दभैरवी उवाच। गुरोः परमकल्याणं कवचं कथये तव। सदाशिवस्य शाकिन्या भैरवानन्दविग्रह। शृणुष्व कामदं नामाद्भुतं कवचमङ्गलं त्रैलोक्यसारभूतं च सर्वविज्ञानविवर्धनं। सर्वमन्त्रौघनिकरं ज्ञानमात्रेण सिद्ध्यति। सर्वगूढप्रियानन्दं सामरस्यं कुलान्तरं। प्रचण्डचण्डिकातुल्यं सर्वनिर्णयसाक्षिणं। सर्वबुद्धिकरानन्दं कुलयोगिमनोगतं। रामसेव्यं शिवं शम्भुसेवितं विशनाशनम्। अप्रकाश्यं महायोगं धनारोग्यविवर्धनं। सर्वसौभाग्यजननं सर्वानन्दकरं परं। सर्वतन्त्रदुर्लभं यत्कथितं रुद्रयामले। विनियोगकथनम् अस्य श्रीशाकिनी सदाशिवकामना नाम महाकवचस्य सदाशिव ऋषिर्गायत्री छन्दः। शाकिनी देवता। सकलहरीं जीवबीजं। मायास्त्रशक्तिः। कामस्वाहा। कीलकं वज्रं। दष्ट्राघोरघर्घरा महोग्रा शाकिनी शक्तिः। सदाशिवमहामन्त्र सिद्धये विनियोगः। ॐ प्रभावा सदा पातु महाकाशाधिशाकिनी। त्रिगुणा चण्डिका पातु क्रोधदष्ट्राकरालिनी। अनन्तानन्तमहिमा महास्त्रदलपङ्कजं। पूर्वाह्णं पातु सततं गायत्री सविता मम। आकाशवाहिनी देवी शिरोमङ्गलमद्भुतं। सर्वदा पातु मे गुह्यं लिङ्गं चक्रं सुधामयं। महामण्डलमध्यस्था पातु मे भालमण्डलं। सहस्रशतकोटीन्दुयोगिनी गणमण्डलं। महाचक्रेश्वरी पातु महाचक्रेश्वरो मम। मुखाब्जं चण्डिका देवी दन्तावलिमनन्तकः। जिह्वाग्रं तालुमूलस्था तालुमूलं मनोजवः। तीक्ष्णदंष्ट्रादन्तमध्यं कण्ठाग्रं चिबुकं शिवः। सदा पातु षोडशारं शाकिनी श्रीसदाशिवः। कण्ठमध्यस्थितं पातु महामोहविनाशिनी। प्रेतराजः सदा पातु महादेवी स्वपङ्कजं। विद्यादेवी महाशक्तिः कूटस्थानं सदाशिवः। महाकाशावलघ्नी मे धूम्रां भोजं च धूर्जटी। कौमुदी पटलाङ्गी मे वर्णषोडशसंज्ञकम्। अकारादिकान्तवर्णान् श्रीदेवी परिपातु मे। हेमचित्ररथस्था मे चित्रिणी पातु मे मधु। अपर्णाया विशुद्धं मे षोडशी षोडशाक्षकम्। पञ्चदुर्गा सहदेवः प्रत्येकं पातु मे दलम्। दीपमासहल्कीं मे प्रवरा पातु मे बला। व्यापनी च नवच्छिन्ना पातु मे दलमण्डलम्। अकालतारिणी दुर्गा शुक्रं चक्रं सदावतु। शाकिनी सो महामाया परिवारान्वितावतु। पञ्चरश्मि नीलकण्ठो मधुपूरं स्वपीठकं। सदा पातु कण्ठपङ्के रुहाश्रयस्वरानपि। कण्ठस्वर्गः सदा पातु कन्दर्पेशो मनोगतिः। शाकिनी शाकविभवा शाकेशी शाकसम्भवा। शाकम्भरीश्वरा पातु सुमनादलषोडशं। सदाशिवः सदा पातु परिवारगणैः सह। हृदयं शाकिनी देवी शिरःस्थानं सदावतु। काकिनी सहितं पातु द्वादशारं कुलेश्वरी। दलद्वादशकं पातु कामनाथः सदाशिवः। अभेदरूपिणी पातु कादिकान्ताक्षरं मम। वाणी मे हृदयग्रन्थिर्देशं तु कपिलेश्वरः। पायान्मेघं च सूर्यास्या विमाया हृत्सुकर्णिकां। तालहस्ता महावाणी पातु मे हृदयान्तरं। शोषिणी मोहिनी वह्निः पातु मे हृदयाम्बुजं। पिलापिप्पलादेशो रतिर्मे हृदयेप्सितं। योगिनी कुलदन्तश्च पातु मे हृत्स्वरानपि। केकरेशो गूढसंज्ञा वज्रधारी हृदम्बुजम्। एकलिङ्गी सदा पातु हृदयान्तः शिवं मम। तदधो मण्डलं पातु भेदाभेदविवर्जिता। अकाललक्षणः पातु पाशनीनाभिमण्डलं। कालकूटस्वरूपो मे नाभिपद्मं प्रपातु मे। चन्द्रचूडा विधुमुखी शाकिनी मे दशाम्बुजं। त्रिवृत्ताकारमुद्रा मे पातु रुद्रश्चलाकिनीं। त्रिखण्डारोहणः पातु डादिभान्ताक्षरानपि। कालिका कपिला कृष्णा घना बाला कपालिनी। ललिता तारिणी सर्वां महामाया दशक्षदं। परिपातु कामदुर्गा लाकिनी पातु मे सदा। सदाशिवः पातु नित्यं मणिपूरं कुलस्थलं। जाड्यनाशकरी दुर्गा मुण्डमाला विभूषिता। मां पातु सप्तरोधात्मा केशवेशी महापदम्। अभया चण्डिका कृष्णा कालिका कुलपण्डिता। वज्रवर्णाधराणाख्या धराधात्री क्षमा रमा। वासुकी वसुधा वाच्या सर्वाणी सर्वमङ्गला। पार्वती सर्वशक्तिस्था पार्वणे परिपातु मां। रणे राजकुले द्यूते वादे मानापमानके। गेहे रण्डे प्रान्तरे च जले च नलमध्यके। सर्वाणि सर्वदा पातु महातन्त्रार्थभूषिता। विजया पद्मनी जाया जानकी कमलावती। एताः पान्तु दिग्विदिक्षु महापातकनाशनाः। अन्तरं पातु लिङ्गस्था लिङ्गमूलाम्बुजं मम। कर्णिकां पातु सततं काञ्चीपीठस्थिता शिवा। अतिवेगान्विता पातु वह्निमण्डलमेव मे। राक्षसी सा सदा पातु जम्बुद्वीपनिवासिनी। जाह्नवी भास्करा मौना मलयस्था मलाङ्गजा। मतितप्ता पापहन्त्री परिपातु विभाकरी। लयस्थानं सदा पातु कुञ्जरेश्वरसंस्थिता। विंशन्त्यर्णमहाविद्या लम्बमाना कुलस्थली। मन्दिरे पातु मां नित्यं वित्तसंहारकारिणी। अनन्तशयना पातु वटमूलनिवासिनी। प्रलये मां काली पातु वटपत्रनिवासिनी। केवलाख्या सदा पातु महाकूर्चस्वरूपिणी। आयुरारोग्यदात्री मे धनं राज्यं सदावतु। कामरूपं गृहं पीठं परिपातु महाबला। बलाका घोरदंष्ट्रा मे उदरं पातु सर्वदा। सर्वरोगहरा पातु मुण्डमाला विभूषिता। आनन्दो नन्दनाथो मे हृदूर्ध्वाब्जं सदावतु। षट्पद्मं सर्वदा पातु नानारूपविहारिणी। अकलङ्का निराधारा नित्यपुष्टा निरीन्द्रिया। षोडशोर्ध्वं महापद्मं द्विदलं पातु सर्वदा। दिग्विदिक्षु सदा पातु साकिन्याद्यष्टशक्तयः। अतिगुप्तस्थलं पातु पापनाशकरी परा। छालनाख्या लिङ्गगुह्ये पातु मे पावनं प्रभा। विप्रचित्ता कोटराक्षी लिपिभूता सरस्वती। चतुर्दलं सदा पातु विभूतिः कामया सह। पान्तु विद्याः सदयिताश्च रिपुपक्षविनाशनाः। कटिदेशं सदा पातु चामुण्डा शूलधारिणी। त्रिनेत्रा सर्वदा पातु भूर्भुवः स्वः स्वरूपिणी। वसन्तादिकलाः पान्तु पामरोग्रप्रतापिनी। षड्भुजा सर्वदा पातु वेदहस्ता प्रपातु माम्। अतिविद्या सर्वविद्या चण्डविद्या प्रपातु मां। वारुणी मदिरा पातु सर्वाङ्गं शाकिनी मम। गृहोदरी सदा पातु सर्वाङ्गं वज्रधारिणी। उल्कामुखी सदा पातु भृगुवंशसमुद्भवा। अकालतारिणी दुर्गा ललिता धर्मधारिणी। विंशतिर्णा महाविद्या सर्वत्र सर्वदावतु। हसकलहरीं विद्या परिपातु सदाशिवा। सहस्रवदना वाणी परिपातु जलोदरी। जलरूपा सदा पातु महोज्ज्वलकलेवरा। षोडशी शकलहरीं सर्वाणी पातु पार्वती। महामत्ता सदा पातु कामनाथप्रपूरका। वामदेवी सदा पातु सर्वांगे देहदेवता। कामपीठस्थिता दुर्गा परिवारगणावृता। सदाशिवः सदा पातु सामवेदस्वरूपगा। श्मशानवासिनी देवी महाकालसमन्विता। आर्या देवी सदा पातु माता पातु महाकला। सर्वत्र कपिला पातु महाभगवतीश्वरी। फलश्रुतिकथनम् इति ते कथितं नाथ महाविद्याफलप्रदं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अतिगुह्यतरं ज्ञानं कवचं सर्वसिद्धिदम्। अमलोदारचित्तः सन्पूजयित्वा सदाशिवं। तथा श्रीशाकिनी देव्याः पूजनं सुमहत्फलम्। राज्यदं धनदं वाञ्छासिद्धिदं धर्मसिद्धिदं। वाचां सिद्धिं करे प्राप्य अष्टसिद्धिकरे भवेत्। काकिनी दर्शनं प्राप्य शाकिनी दर्शनं भवेत्। मन्त्रसिद्धिं तन्त्रसिद्धिं क्रियासिद्धिं लभेत् ध्रुवम्। आकाशगामिनी सिद्धिकरे तस्य विराजते। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। धृत्वा कवचराजं तु राजत्वं लभते ध्रुवम्। महापातककोटिश्च हत्वा राजत्वमालभेत्। वने वृक्षतले स्वस्थमूले स्थित्वा पठेद्यदि। त्रिसन्ध्यं दशधा जप्त्वा शतधा वा सहस्रधा। स भवेत् कल्पवृक्षेशो भूमिशो नात्र संशयः। कोटिवर्षसहस्राणि चिरजीवी स योगिराट्। महासिद्धो भवेद्धीमान् महापातकनाशकृत्। मासार्धेन भवेद् योग्यो विप्रो गुणसमन्वितः। वर्षैकेण क्षत्रियश्च वैश्यो वर्षचतुष्टये। शूद्रो द्वादशवर्षेण योगी भवति पाठतः। एवं महाफलं नित्यं कवचं यः पठेत् सुधीः। भोगमोक्षौ करे तस्य किमन्यैर्बहुभाषितैः। भोगमोक्षौ करे तस्य किमन्यैर्बहुभाषितैः। श्रीरुद्रयामले उत्तरतन्त्रे महातन्त्रोद्दीपने सिद्धमन्त्रप्रकरणे षट्चक्रप्रकाशे भैरवभैरवी संवादे सदाशिवशाकिनी कवचफलादेशो नाम 70तमः पटलः। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।